इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। पाकिस्तानाधिकृत जम्मूकश्मीरप्रदेशे मानवाधिकार उल्लङ्घनाय पाकिस्तानदेशः उत्तरदायी भवेदिति भारतं भाषते। हरियाणाराज्यस्य रोहतकनगरे साबर दुग्ध उद्योगस्य उद्घाटनावसरे केन्द्रीय सहकार मन्त्री अमितशाहः आह यत् भारतस्य दुग्धक्षेत्रे गतैकादशवर्षेषु 70% यावत् वृद्धिः अभवदिति। वित्तमन्त्री निर्मला सीतारामनः वैश्विक अस्थिरतायाः मध्ये देशस्य अर्थव्यवस्था स्थितिस्थापिका अस्तीति प्रत्यपादयत्। आकाशवाण्याः उच्चमूल्याङ्कितस्य मन की बात इति कार्यक्रमस्य अद्य 11 वर्षाणि पूरितानि। अपि च भारतीय भारोत्तोलिका मीराबाई चानू नॉर्वे देशस्य फोर्डे नगरे आयोजितायां विश्व भारोत्तोलन चैम्पियनशिप्स इति प्रतिस्पर्धायां रजतपदकम् अजयिषीत्। अथ वार्ताः विस्तरेण। भारतम् अद्य अवदत् यत् पाकिस्तानाधिकृत जम्मूकश्मीरप्रदेशे भयावहतया मानवाधिकारोल्लङ्घनाय पाकिस्तानस्य उत्तरदायित्वं निश्चीयते। नवदेहल्यां वार्ताहरसम्मेलने एकस्य प्रश्नस्य प्रत्युत्तरे विदेशमन्त्रालयस्य प्रवक्ता रणधीर जयसवालः पाकिस्तान अधिकृतस्य जम्मूकश्मीरस्य अनेकेषु क्षेत्रेषु क्रूरतायाः प्रतिवेदनानि सन्ति आगतानीति अधोरेखितवान्। हमने पाकिस्तान के कब्जे वाले जम्मू कश्मीर के कई एक इलाकों में विरोध प्रदर्शनों की रिपोर्टें देखी हैं, जिनमें पाकिस्तानी बलों द्वारा निर्दोष नागरिकों पर किए गए अत्याचार भी शामिल हैं। हमारा मानना है कि पाकिस्तान के दमनकारी रवैये और इन क्षेत्रों से संसाधनों की संगठित लूट का स्वाभाविक नतीजा है और इन क्षेत्रों पर उसका जबरन और अवैध कब्जा अभी भी बना हुआ है। पाकिस्तान को अपने भयानक मानवाधिकार उल्लंघनों के लिए जवाबदेह ठहराना जाना चाहिए। केन्द्रीय गृह सहकार मन्त्री अमितशाहः अवदत् यत् देशस्य दुग्धक्षेत्रे गतैकादश वर्षेषु 70% वृद्धिः अभवदिति। सः अवदत् यत् इदं विश्वस्य द्रुतगत्या वर्धमानं क्षेत्रमस्ति। मन्त्री अद्य रोहतक IMT इत्यत्र सावर डैरी इत्यस्य नवनिर्मितस्य उद्योगभवनस्य उद्घाटनम् अकरोत्। श्रीशाहः अवदत् यत् सावर डैरी इत्यनेन सपादत्रिशतकोटिरूप्यकाणां निवेशेन सम्पूर्णदेशस्य बृहत्तमस्य उद्योगभवनस्य निर्माणं कृतमस्ति। सः अवदत् यत् एतद् दुग्धस्य उत्पादनं कुर्वतां कृषकाणां कृते लाभप्रदं भविष्यति, सम्पूर्णस्य राष्ट्रिय राजधानीति क्षेत्रस्य आवश्यकताः च पूरयिष्यति। सः अवदत् यत् दुग्धस्य क्रयणं प्रतिदिनं 650 लाख लीटर परिमितमस्ति। आज साबर डेयरी ने दूध का उत्पादन करने वाले किसानों के कल्याण के लिए लगभग 350 करोड़ से पूरे देश का सबसे बड़ा दही, छाछ और योगर्ट बनाने का काम और मिठाई का प्लांट बनाने का काम आज पूरा किया। यहीं से पूरे NCR की जरूरतें पूरी होगी। मित्रों, साबर डेयरी इसने साबरकांठा जिले से शुरुआत कर 9 प्रदेशों के दूध उत्पादकों के लिए एक बहुत बड़े मौके का सृजन किया है। वित्तमन्त्री निर्मला सीतारामनः विकसित भारतस्य लक्ष्यपूर्तये 8% GDP इत्यस्य वृद्धेः आवश्यकता अस्तीति अवदत्। नवदेहल्यां कौटिल्य आर्थिक सम्मेलनस्य उद्घाटनसत्रं सम्बोधयन्ती श्रीमती सीतारामनः दृढतया उक्तवती यत् देशस्य अर्थव्यवस्था स्थितिस्थापिका अस्ति तथा च सुस्थिरतया वर्धमाना चाप्यस्ति। सा अधोरेखितवती यत् प्रधानमन्त्रिणा नरेन्द्रमोदिना द्वयोः मार्गयोः गतिः निर्धारिता अस्तीति। प्रथमः मार्गः 47,200 विकसित भारतस्य लक्ष्यं साधयितुं केन्द्रितः अस्ति। अपरश्च तथैव। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सौम्येव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति।
प्रधानमन्त्रिणः नरेन्द्रमोदिनः मन की बात इत्यस्य आकाशवाण्याः मासिक कार्यक्रमस्य अद्य 11 वर्षाणि सम्पूरितानि, यस्य प्रथमं प्रसारणम् आकाशवाण्यां 14धिक-2000तमे वर्षे विजयदशम्यां समजायत। अवधेयं यत् साम्प्रतं यावत् प्रधानमन्त्रिणा 26 प्रकरणेषु राष्ट्रं सम्बोधितम्। अस्य कार्यक्रमस्य विषये अस्माकं वार्ताहरैः संसूचितं यत् मन की बात केवलम् आकाशवाण्याः कार्यक्रमः नास्ति, वरम् एकः सांस्कृतिक सामाजिक परिवर्तनस्य प्रतीकभूतो विद्यते, यः राष्ट्रस्य सर्वाणि क्षेत्राणि यावत् सम्प्राप्तः अस्ति। एतेषु 11 वर्षेषु प्रधानमन्त्रिणा अनेके सामाजिको सांस्कृतिक पर्यावरणीय आचार सम्बद्ध विषयाः स्पृष्टाः, यैः राष्ट्रे सकारात्मक प्रभावः उत्पादितः। मन की बात इति कार्यक्रमः प्रधानमन्त्रिणः जनैः सह संवादाय प्रमुखः मञ्चः अस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना एकस्मिन् प्रकरणे प्रोदीरितं यत् मन की बात कार्यक्रमस्य यथार्थनायकाः श्रोतारः एव सन्तीति। मन की बात के श्रोता ही इस कार्यक्रम के असली सूत्रधार हैं। मन की बात की यात्रा ने एक ऐसी माला तैयार की है जिसमें हर एपिसोड के साथ नई गाथाएं, नए कीर्तिमान, नए व्यक्तित्व जुड़ जाते हैं। मेरे लिए मन की बात ये एक कार्यक्रम नहीं है, मेरे लिए एक आस्था, पूजा, व्रत है। वायुसेनायाः प्रमुखः एयर चीफ मार्शल अमरप्रीत सिंहः अवदत् यत् ऑपरेशन सिन्दूर इति एकेन विशिष्ट संघर्षरूपेण स्मर्यते, यत्र यथार्थतया अस्माभिः स्वलक्ष्यं साधितम्। अनेनाभियानेन पाकिस्तानदेशः अधोमुखीति कृतश्च। अद्य नवदेहल्यां 93तमं वायुसेना दिवसस्य वार्षिकोत्सवं सम्बोधयन् सः अवदत् यत् भारतदेशः पाकिस्तानस्य अनेकान् लक्ष्यान् आक्रान्तवान्, अपि च अभियानावसरे पाकिस्तानस्य 5 युद्धविमानान्यपि नष्टीकृतानीति। मुख्यमन्त्रिणा नीतीशकुमारेण अद्य मुख्यमन्त्री महिला वृत्त्यवसर योजनायान्तर्गतं 25 लक्ष लाभार्थिनीभ्यः प्रत्यक्ष लाभ हस्तान्तरणेन प्रत्येकस्याः वित्तकोषे 10,000 रूप्यकाणि स्थानान्तरितानि। आहत्य 500-200 कोटि रूप्यकाणि प्रत्यक्ष लाभ हस्तान्तरणरूपेण प्रदत्तानि। मध्यप्रदेशस्य छिन्दवाड़ा मण्डले बालेषु ब्रिक् रोगस्य प्रकरणानि निरन्तरं वर्धमानानि सन्तीति चिन्ताजनकं विवरणम् अस्ति। अद्यावधि अनेन रोगेण 6 बालाः मृताः, अन्ये च बहवः गभीरतया सन्ति, ये जबलपुर नागपुर नगरयोः प्रमुखेषु चिकित्सालयेषु प्रवेशिताः सन्ति। प्रभाविताः बालाः 1-5 वर्षाणां मध्यवयीयाः सन्ति। प्रशासनं च पूर्णतया जागरूकम् अस्ति। स्वास्थ्य विभागः अस्मिन् क्षेत्रे बालानां निरीक्षणं परीक्षणं च कुर्वन् अस्ति। उत्तरप्रदेशस्य बरेली मण्डले स्थितिः शान्ता नियन्त्रिता च अस्ति। शुक्रवासरे प्रार्थनायाः प्राक् अनेकेषु संवेदनशीलक्षेत्रेषु सुरक्षावृद्धिः आसीत्। प्रशासनेन मण्डले अन्तर्जालसेवायां दिनद्वयस्य प्रतिबन्धो घोषितोऽस्ति। वियतनामदेशे टाइफून बोवालोई इत्यनेन सागरीय झञ्झावातेन मृतानां संख्या 51 यावत् वर्धितास्ति। सर्वकारस्य विपत् प्रबन्धन संस्थायाः प्रतिवेदनानुसारं प्रचण्डवृष्ट्या जलप्लावनेन च 40 जनाः लुप्ताः, अन्ये च 1,500 जनाः व्रणिताः अजायन्। भारतीय ऋतुविज्ञान विभागेन अद्य बिहारे छत्तीसगढ़े च अतिवृष्टेः पूर्वानुमानं प्रख्यापितम्। सहैव रेड अलर्ट इति रक्तवर्णीय संचेतना प्रसारिता। एवमेव विभागेन पूर्वोत्तरभारते मध्यप्रदेशे, पूर्वोत्तरप्रदेशे, झारखण्डे, ओडिशायां, पश्चिमवङ्गे च अतिवृष्टेः संभावना प्रकटिता। भारतीय भारोत्तोलिका मीराबाई चानू नॉर्वे देशस्य फोर्डे नगरे आयोजिते 25-200तमवर्षस्य विश्व भारोत्तोलन चैम्पियनशिप्स इति प्रतिस्पर्धायां 48 किलोग्राम वर्गस्य स्पर्धायां रजतपदकम् अजयिषीत्। क्रिकेट क्रीडायां च अन्ते क्रिकेट क्रीडायां भारतदेशः प्रभुत्वस्थितौ अस्ति, यतोहि भारतं 4 स्तोभैः 48-400 धावनाङ्कान् समर्जयत्। ध्रुव जुरेलः, रवीन्द्र जडेजा, केएल राहुलश्च शतकम् अवाप्य अग्रत्वं स्थानं भजन्ते। इति वार्ताः।